श्रीमद्वेदांत दीपे तृतीये साधनाध्याये चतुर्थे अंगपादे पंचमं क्रमप्राप्तम् अधिकरणं सर्वापेक्षाधिकरणम् इदमपि अधिकरणम् एकसूत्रात्मकं सर्वापेक्षा च यज्ञादिश्रुतेः अश्ववत् इति। तदत्र आदौ अस्य अधिकरणस्य पारायणं सर्वापेक्षा च यज्ञादिश्रुतेः अश्ववत् कर्मवत्सु गृहस्थेषु किं यज्ञादिकर्मापेक्षा विद्या उत तत्रापि केवलैव इति संशयः। ऊर्ध्वरेतस्तु यज्ञाद्यनपेक्षैव अमृतत्वं साधयति चेत् कर्मनिरपेक्षायाः विद्यायाः एव साधनत्वम् अभ्युपगमनीयं। तथा सति गृहस्थेष्वपि तन्निरपेक्षैव साधयितुं समर्था इति पूर्वः पक्षः। न हि स्वर्गादिसाधनभूतम् अग्निहोत्रादिकर्म पुरुषभेदेन नानाविधाङ्गकं दृष्टं विविदिषन्ति इति शब्दोऽपि भेदनेच्छायामेव कर्मणि विनियुङ्क्ते न विद्यायाम्। राद्धान्तस्तु कर्मवत्सु गृहस्थेषु यज्ञादि सर्वकर्मापेक्षा विद्या। कुतः यज्ञादिश्रुतेः तमेतं वेदानुवचनेन ब्राह्मणा विविदिषन्ति यज्ञेन दानेन तपसा नाशकेन इति हि यज्ञादयो विद्याङ्गत्वेन विनियुज्यन्ते। अतः गृहस्थेषु कर्मापेक्षा विद्या। इच्छायाः इष्यमाणप्रधानत्वात् विविदिषन्ति इति इष्यमाणं ज्ञानमेव इत्यवगम्यते। यथा अश्वो गमनसाधनभूतोऽपि स्वपरिकरबन्धरूपपरिकर्मापेक्षः एवं मोक्षसाधनभूता विद्या नित्यनैमित्तिकपरिकर्मापेक्षा। ऊर्ध्वरेतस्तु च स्वाश्रमविहितं कर्मैव परिकर्म भवतीति तेष्वपि विद्यासम्बन्धः शास्त्रादवगम्यते। शास्त्रैकसमधिगम्ये हि यथाशास्त्रम् अभ्युपगमनीयम् सूत्रमपि व्याख्यातम्। सरलम् अधिकरणं सरलः आक्षेपः। पूर्वतन अधिकरणे ये परं परिव्राजकाः वर्तन्ते उत्तमाश्रमिणः ऊर्ध्वरेताः तेषां कृते कर्मणि अनधिकारः यज्ञादिकर्मणि अनधिकारः शास्त्रसिद्धः शास्त्रसम्मतश्च। अतः तेषां कृते यज्ञादिकर्मसम्बन्धं विनैव ब्रह्मविद्यायाम् अधिकारः। येषां यत्र अधिकारः नास्ति तेषां कृते तद्विनैव ब्रह्मविद्यायाम् अधिकारः इति तु स्पष्टरूपेणैव अस्माभिः अवगतमेव अवगन्तव्यमेव। अतएव ये परं यस्मिन् आश्रमे वर्तन्ते ते तस्मिन्नेव आश्रमे विद्यमानाः सन्तः भक्तिप्रपत्यादिना मोक्षाधिकारिणः भवन्ति। तत्तादृशं मोक्षं च अधिगच्छन्ति। अतएव अन्यान्य आश्रमेषु सम्भूताः अपि भक्ताः मोक्षाधिकारिणः अभवन् मोक्षलोकं च अध्यगच्छन् इति च श्रूयते।
अतः उत्तमाश्रमिणां कृते तु अग्निपरित्यागः अभवत्। अतः तेषां कृते अग्निविद्यायाम् अग्नौ अधिकारः नास्ति। अतः तद्विनैव तेषां कृते ब्रह्मविद्यायां प्रवेशः। यदि एकवारं ब्रह्मविद्यायां प्रवेशः कर्म विनैव इत्युक्तं तर्हि कर्म सम्बन्धविनैव गृहस्थादीनां कृतेपि कदाचित् भवितुमर्हति। तेपि अग्निपरित्यागं कुर्युः। अग्निपरित्यागं कृत्वा तद्विनैव ब्रह्मविद्यायाम् अधिकारिणः भवितुमर्हन्ति खलु। तर्हि तत्र एकत्र अवकाशः दत्तः चेत् स च अवकाशः येभिरपि किञ्चिदिव उपादातुं प्रयत्नः आस्थीयते। यदि कदाचित् एवं रूपेण कुर्वन्ति तर्हि यज्ञादिसम्बन्धं विनैव सर्वेपि भवेयुः। तेषां तु तर्हि मृत्युपरिपाकः एव न भवति, कर्मपरिपाकः एव न भवति। अविद्यया मृत्युं तीर्त्वा इति मृत्युतरणमेव न भवति। अतः आशङ्क्य स्पष्टरूपेण उपपादयति एतेषां कर्माधिकारिणां कृते यज्ञादीनाम् अपेक्षा पूर्णरूपेण वर्तते। सर्वापेक्षा कुतः? एतेषां कृते यज्ञादिश्रवणात्। कर्म अधिकृत आश्रमिणः ये वर्तन्ते गृहस्थाः विशेषतः तेषां कृते ब्रह्मविद्या कर्मसापेक्षैव निष्पन्ना भवति, कर्मनिरपेक्षा न निष्पन्ना भवति। कर्मपरित्यागे सति तेषां कृते ब्रह्मविद्यायां निष्पत्तिः एव न भवति। अत एव कर्मपरित्यागः नित्यनैमित्तिकप्रायश्चित्तादयः अपरिहार्याः इत्येवं रूपेण उच्यते। एतदपि अस्माभिः स्पष्टम् अवधेयम् यदत्र गृहस्थानां कृते अग्नेः परिरक्षणक्रमः अपि प्रोक्तः। अग्निपरिरक्षणपुरस्सरम् औपासनादिकं सः कुर्यात्। अग्नित्रयपरिरक्षणं कुर्यात्, दर्शपूर्णमासादिकं कुर्यात्। तत् करोति चेत् तर्हि तत्कृते स्वर्गादिप्राप्तिर्वा इन्द्रलोकादिप्राप्तिर्वा इन्द्रादिलोकावाप्तिर्वा इति चेत् न विनियोगपृथक्त्वन्यायेन सोऽपि एतत्कृते ब्रह्मविद्याङ्गभूतमेव भवति, परमपुरुष अवाप्तावेव विनियुज्यमानं भवति। तत्तु पूर्वमेव भणितम्। एवञ्च एकमपि कर्म परित्यक्तुं न शक्नोति एषः विहितम्। अत एव असकृत् उपपादयन्ति। वैश्वदेवादिकमपि न परित्यक्तुं शक्नोति। स्नानाङ्ग देव ऋषि पितृतर्पणादिकञ्च एषः जलेनैव कुर्यात्, प्रत्यहं कुर्यात्। यदि कदाचित् वैश्वदेवादिकं कर्तुं योग्यरूपेण अग्निसम्बन्धादिकं न भवति तदानीमपि एतस्य कृते सदवकाशः दत्तः। कदाचित् जलेनापि एषः वैश्वदेवपरिकल्पनं कर्तुं शक्नोति इत्यादिना। तत्सर्वञ्च अनुष्ठानप्रकाशिकग्रन्थादिकम् अवलोकयामः चेत् अस्मत्कृते दृढतरं परिज्ञानं भवति। अतः यज्ञादिकर्मापेक्षा गृहस्थेषु अनिवार्यरूपेण भवत्येव गृहस्थादिषु इत्येव वक्तव्यम्। अत एव पूर्वजाः कदाचित् कर्तुं न शक्यते चेत् तन्मन्त्रपुरस्चरणं वा करोतु इत्येवं रूपेण आदिशन्ति। ब्रह्मचारी लौकिकाग्नौ तत्कृते तु समिदाधानप्रक्रिया वर्तते, तेन अवश्यं कर्तव्यमेव। यदि कदाचित् कर्तुं न शक्यते तर्हि
लौकिकाग्निपरिकल्पनं मानसं कृत्वा मानसपरिकल्पनपुरस्सरं तन्मन्त्राणां पुरस्चरणं वा एषः कुर्यात्। एवञ्च तत् वेदाध्ययनं स्वाध्यायः तदङ्गभूतत्वेन रूपेण एषः प्रत्यहं पारायणम् अवश्यमेव एषः कुर्यात्। तदर्थमपि एतेषां कृते अधिकारः स्पष्टरूपेण विहितः। अतः पूर्वतन अधिकरणे अग्निविद्यायाम् अधिकारं विनैव उत्तमाश्रमिणाम् ऊर्ध्वरेतसां कृते तु अवकाशो अस्ति खलु इति कृत्वा अत्रैव तत्सम्बन्धित्वेन रूपेण आक्षेपं कृत्वा समाधानं ब्रवीति। कर्मवत्सु गृहस्थेषु, गृहस्थाः इति चेत् कर्मवन्तः, कर्मवत्वं तेषाम् असाधारणं परिलक्षणम्। कर्मसम्बन्धः अनिवार्यः तेषां कृते। अतः कर्मवत्सु गृहस्थेषु किं यज्ञादिकर्मापेक्षा विद्या उत तत्रापि केवलैव विद्या, नाम यज्ञाद्यनपेक्षा एव विद्या इति संशयः। कुतः? ऊर्ध्वरेतस्य यज्ञाद्यनपेक्षैव अमृतत्वम्, अमृतत्वसाधनं प्रधानं, मोक्षप्राप्तिः प्रधानं, परमपुरुषावाप्तिः परमपुरुषलोकावाप्तिः तत् विनैव भवति चेत् किमर्थं एषः अपि एतस्मिन् विषये क्लेशादिकं सहेत। मधु गृहस्य अट्टे एव समुपलभ्यते तर्हि वनादिकं काननादिकं वा कुतः अटति? किमर्थम् अटति? न अटेत् खलु। अतः ऊर्ध्वरेतस्सु यज्ञाद्यनपेक्षैव अमृतत्वं साधयति इति चेत् कर्मनिरपेक्षायाः विद्यायाः एव साधनत्वम् अभ्युपगमनीयम्। तेषां कृते अमृतत्वं साधयति चेत् कर्मनिरपेक्षा विद्या साधयति इति ज्ञातं। नाम केवलात् ज्ञानात् मोक्षः, केवलात् उपासनात् ज्ञानात् मोक्षः इति ज्ञायते। अस्तु तर्हि उपासनमेव कर्म मास्तु, आश्रमविहितं कर्म, वर्णोचितं च कर्म मास्तु। तथा सति गृहस्थेषु तन्निरपेक्षैव साधयितुं समर्था। गृहस्थेषु कर्मनिरपेक्षैव विद्या अमृतत्वं साधयितुं समर्था भवति इति ज्ञायते। न स्वर्गादिसाधनभूतम् अग्निहोत्रादिकं कर्म वर्तते एव, तत् पुरुषभेदेन नानाविधाङ्गकं दृष्टम्। यथा पुरुषः कर्मणि सम्बद्धः भवति तथा तत्कृते कर्म सहकरोति। केषाञ्चित् कृते किञ्चिदेव कर्म अलं, केषाञ्चित् कृते विस्तृतं कर्म अपेक्षितं भवति। केचन तु कर्मसंस्पर्शमेव कुर्वन्तः विद्यायां निरताः सन्तः मोक्षलोकं साधयितुम् अर्हन्ति इत्येवं रूपेणापि ज्ञायते। अतः नानाविधरूपेणैव अङ्गकं तत् कर्म भवति इति तु दृष्टम्। यद्यपि तत्र विविदिशन्ति यज्ञेन दानेन इति वर्तते, परन्तु वेदन इच्छायामेव कर्मणः विनियोगः। यदि अहं कर्मद्वारा एव परं ब्रह्म वेत्तुं, ज्ञातुम्, उपासितुम्, अवगन्तुम् इच्छामि तदानीमेव कर्म मत्कृते अपेक्षा। यदि कर्म विनैव अहं साक्षात् विद्यायामेव प्रवृत्तो भवामि, अधिकारी अस्मि, ज्ञातुं शक्नोमि, तस्य अपेक्षा एव नास्ति इति कृत्वा भवामि, ये विविदिशन्ति कर्मद्वारा तेषां कृते एव कर्म इत्येव शास्त्रं विदधाति इति किमर्थं न स्यात्। अतः विद्यायां सर्वत्रापि कर्मणः अपेक्षा वर्तते इति तु न स्यात् इति प्रबले पूर्वपक्षे प्राप्ते उच्यते। राद्धान्तस्तु यतोहि एषः मनुष्यः
इंटेलेक्चुअल वर्तते खलु प्रतिभावान् बुद्ध्या एव सर्वम् आलोचयति अतः बुद्धिमान् इति कृत्वा बुद्ध्या एकस्य कृते अवकाशः दत्तः चेत् मत्कृते किमर्थं न स्यात् यद्यपि कर्मापेक्षां विनैव विद्या अमृतत्वं साधयति इति अभूत् चेत् तत् कर्मापेक्षां विनैव विद्या मत्कृतेपि साधनं भवेत् तत् अतः तद्विनैव अहं कर्तुं शक्नोमि किञ्च कर्म इत्याकारकम् अधिकारिभेदेन तस्य कृते तत् अङ्गं तत्तादृशमेव भवति अहं तु बहुद्रव्यायाससाध्यं कर्मादिकं कृत्वैव तद्वारा विद्याम् अधिगम्य मोक्षम् अधिगन्तुं शक्नोमि केचन एवं वर्तन्ते तेषां कृते बहुद्रव्यायाससाध्यं कर्मादिकं तादृशम् अपेक्षितं न भवति केवलं किञ्चित् विहितम् आश्रमविहितं यद्यत् कर्म वर्तते तत्सर्वं किञ्चित् स्पृशन्तः एव कुर्वन्तः ते साधयितुमर्हन्ति विद्यायाम् अधिकृत अधिकारिणः भवन्ति कर्म इत्याकारकं किं करोति मृत्युतरणं करोति पापविनाशं करोति तत्पापविनाशम् अभूत् विनाशः अभूत् चेत् एषः विद्याधिकारी भवत्येव नाम यावता विद्यायां पूर्णरूपेण ब्रह्मविद्यायां ब्रह्मोपासने अवस्थितिः न भवति तावता एव कर्मसम्बन्धः भवति अधिकाधिकरूपेण अन्यत्र सर्वत्रापि केवलं संस्पर्शमात्रम् अतएव केचन प्रपन्नाः साक्षात् परमपुरुषे एव लीनाः सन्तः सन्ध्यावन्दनादिकमपि केवलं स्पर्शमात्रं कुर्वन्तः एव विहितं कर्तव्यम् इति दृष्ट्या कुर्वन्ति तत्तादृशानां कृते तु पुरुषभेदेन नाम तेषां कृते तत् एव अलम् अस्मत्सदृशानां कृते तु तत्तादृशं कर्मादिकम् अत्यधिकं क्रियते चेदपि अल्पमेव भवति यतोहि मृत्युतरणं कर्तव्यं खलु पापविनाशः भवेत् खलु तस्य आधिक्यात् तत्सम्बन्धः अधिकादधिकः भवति केषाञ्चित् कृते तु तादृशं न भवति अतः पुरुषभेदेन कर्मसम्बन्धोऽपि तादृशः वर्तते इत्येवं रूपेण ज्ञायते एवञ्च एतत् विहितं यद्यपि विविदिशन्ति इति ये परं कर्म द्वारा वेत्तुमिच्छन्ति तेषां कृते एव कर्मसम्बन्धः पूर्णरूपेण भवति अन्येषां कृते कर्मसंस्पर्शः एव अतः वेदनेच्छायामेव कर्माणि तेषां कृते विनियुङ्क्ते न सर्वत्रापि विद्यायां कर्मणः विनियोगः इत्येवं रूपेणापि बुद्ध्या प्रतिभया विचिन्त्य पूर्वपक्षं कुर्वन्ति चेत् तदानीं वदति एवं रूपेण बुद्ध्या विचिन्त्य प्रतिभया विचिन्त्य स्वकीय आश्रमोचित वर्णोचित कर्मादिकं परित्यक्तुं वयम् अधिकृत अधिकारिणः नैव अतः स्पष्टयति राद्धां तस्तु कर्मवत्सु गृहस्थेषु यज्ञादि सर्वकर्मापेक्षा यज्ञादीनां च सर्वेषां कर्मणाम् अपेक्षा एतेषां कृते वर्तते एव अतएव गृहस्थाः केचन कदाचित् तत्तादृशं कर्मादिकं कर्तुं न प्रभवन्ति चेदपि कर्मविरोधं न कुर्वन्ति कुर्यात् सः कर्तव्यमेव वयमपि यावत् शक्यं तत्र अन्विताः भवेम इत्येवं रूपेणैव अन्वयं प्राप्नुवन्ति अतः कर्मापेक्षा वर्तते एव यज्ञादि सर्वकर्मापेक्षा अस्ति कुतः श्रुतेः यज्ञादिश्रुतेः श्रवणात् वाक्यं स्पष्टं तमेतं वेद अनुवचनेन ब्राह्मणा विविदिशन्ति ब्राह्मणाः अनुवचनेन ब्रह्मणि रताः उपासकाः उपासनं कुर्वन्ति वेत्तुमिच्छन्ति कथं
ಯಜ್ಞೇನ ದಾನೇನ ಅನಾಶಕೇನ ತಪಸಾ ಅನಾಶಕೇನ ಯಜ್ಞೇನ ಅನಾಶಕೇನ ದಾನೇನ ಅನಾಶಕೇನ ತಪಸಾ ಇತಿ ಅನಾಶಕತ್ವಂ ಸರ್ವತ್ರಾಪಿ ಅನ್ವಯಃ ನಾಮ ನಿರಂತರ ಯಜ್ಞೇನ ನಿರಂತರ ದಾನೇನ ನಿರಂತರ ತಪಸಾ ನಾಶರಹಿತೇನ ಇತ್ಯರ್ಥಃ ನೈರಂತರ್ಯಮಪೇಕ್ಷಿತಂ ತಪಸಿ ಅಪಿ ನಾಶಃ ನ ಭವೇತ್ दानेपि नाशः न भवेत् विच्छेदः न भवेत् इत्यर्थः अविच्छिन्नेन यज्ञेन अविच्छिन्नेन दानेन अविच्छिन्नेन च तपसा प्रधानं तु अविच्छिन्नं तपः अतः तदङ्गरूपेण दानं यज्ञः अपि अतः तपः इत्याकारकः अपि दानयज्ञादिकं विना न सेत्स्यते तपाभावे परमपुरुषस्य अनुसन्धानं न भवितुमर्हति तपः इत्येवं रूपेण आयाति चेत् तत् कायक्लेशरूपमेव तपः इत्येवं रूपेण आयाति चेत् तत्र नित्यनैमित्तिकप्रायश्चित्तादिकर्मादिकं तदर्थम् अपेक्षितरूपेण स्नानादिकं तदर्थम् अपेक्षितरूपेण शिखायज्ञोपवीतादिकं तदर्थम् अपेक्षितरूपेण आश्रम विहित संस्कारादिकं निखिलमपि अपेक्षितमेव तदर्थम् अपेक्षितरूपेण सत्यवचनम् इत्यादिकमपि अचौर्यम् इत्यादिकमपि गुणगणादिकम् अपेक्षितमेव भवति तद्विना येषः यज्ञादिसम्बन्धादिकं विना कथमपि ब्रह्मविद्यायाः कृते अधिकारी भवितुमेव नार्हति अतः विद्याङ्गत्वेन यज्ञादयः तत्र विनियुज्यन्ते शास्त्रे अतः गृहस्थेषु विद्या कर्मापेक्षा केवलम् ऊर्ध्वरेताः ये वर्तन्ते तेषां कृते एव विद्यायां कर्मापेक्षा नास्ति कुतः अग्नौ अनधिकारश्रवणात् श्रुतौ विहितत्वात् तेषां कृते विद्यायाः अंगभूतत्वेन कर्म इत्यर्थः विद्यांगभूतं कर्म किमर्थमिति चेत् अविद्यया मृत्युं तीर्त्वा विद्यया अमृतमश्नुते इति विहितत्वात् तत्र विविदिषन्ति इत्युक्तं खलु अतः वेदनेच्छायामेव कर्मणि विनियोगः कर्माणि विनियुङ्क्ते वेदनेच्छा नास्ति चेत् कर्मणां विनियोगो नास्ति इत्येवं रूपेण कदाचित् चिन्तयति चेत् तदानीं स्पष्टयति विविदिषन्ति पूर्वमपि एतद्वाक्यम् आगतम् इच्छायाः इष्यमाणप्रधानत्वात् इत्येवं रूपेण भाष्यग्रन्थेऽपि आचार्याः विविदिषन्ति इत्येवं रूपेण वाक्यं स्वीकृत्य तत्र इच्छायाः इष्यमाणप्रधानत्वात् इच्छा कदा भवति यत् इच्छायाः विषयः यो वर्तते सः प्रधानः भवति विविदिषन्ति वेत्तुमिच्छन्ति कं वेत्तुमिच्छन्ति परं ब्रह्म वेत्तुमिच्छन्ति परं ब्रह्मरूपविषयः यो वर्तते तत्प्रधानं नाम तत्प्राप्त्यर्थमेव इच्छा तत्प्राप्त्यर्थमेव इच्छा इति चेत् परमपुरुषप्राप्त्यर्थम् इच्छा इत्येवं रूपेण भवति चेत् तदानीं यज्ञादिकम् अनिवार्यं भवति कर्म तत्र इच्छाविषयो नास्ति परं ब्रह्म इच्छाविषयरूपेण भवति अतः इष्यमाणप्रधानत्वात् तत्र विविदिषन्ति इति इष्यमाणं किं तत् वेदनं परं ब्रह्म ज्ञानमेव कथम् इति चेत् ज्ञानस्य कृते तु परिकरस्य सम्बन्धः अस्त्येव विद्या इत्यायाति चेत् तस्य परिकरो भवत्येव परिकरं विना परिकर्मादिकं विना तत् साधितमेव न भवति नाम मृत्युतरणं विना विद्यायां प्रवेशः एव न भवति विद्यायाः कृते अधिकृत अधिकारी अपि न भवति उपासनं कर्तुमेव न प्रभवति मृत्युतरणं न भवति चेत् पापविनाशः न भवति चेत् वयमपि कदाचित् चिन्तयामः खलु
परमपुरुषस्य ध्यानार्थं वयम् अनुसन्धानार्थं मन्त्रपुरस्चरणादिपुरस्सरं न्यासादिकमपि विधाय वयम् उपविशामः। निरन्तरं ध्यानं कर्तुमेव जपादिकमपि कुर्मः। पुरस्चरणपुरस्सरं मालापुरस्सरं परमपुरुषस्य अनुसन्धानं कर्तुं प्रयतामहे, परन्तु अस्माकं मनः तत्र स्थिरमेव न भवति। तत्र कारणं किमिति चेत् अस्माकं पापमेव। विच्छेदः भवति, ज्ञानं स्थिरमेव न भवति, एकत्र तिष्ठत्येव न। तत् कथं तिष्ठति चेत् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। विषयवैराग्यं भवेत्। परमपुरुषस्य निरन्तर अनुसन्धाने अभ्यासः भवेत्। सततं ध्यानं कुर्यादेषः, अनुसन्धानं कुर्यात्। निरन्तरं परमपुरुषस्य समाराधनपुरस्सरं तत्र स्थिरो भूत्वा अनुसन्धानं कुर्यात्। तदर्थम् अभ्यासं करोति चेदेव मनः मन्दं मन्दं स्थिरं भवति। प्रथमे दिने एकं क्षणं भगवती मनः तिष्ठति, द्वितीये तृतीये क्रमेण च एषः निरन्तरं भगवदनुसन्धान पुरस्सरः भवितुमर्हति। विना अभ्यासः सः शक्येव नास्ति। अतः स्पष्टयन्ति तदङ्गभूतपरिकरं विना तत्र प्रवेशो नास्ति। विद्यायाः अङ्गभूतकर्मसम्बन्धं विना एतस्य कृते तत्र सिद्धिः एव न भवति, स्थिरता एव न भवति, अधिकारः एव न भवति। यथा गमनसाधनभूतः अश्वः गमनसाधनभूतः, परन्तु केवलः अश्वः वर्तते चेत् गन्तुं शक्नोति वा? तत्परिकररूपेण तत्कृते यद्यत् आसनादिकं साधनादिकं तद् यदि रथादिकं वा सर्वं तु अपेक्षितमेव भवति। स्वपरिकरबन्धरूपकर्मापेक्षः अश्वः यथा एवं मोक्षसाधनभूता विद्याया वर्तते सा स्वपरिकरभूत स्व आश्रमोचित वर्णोचित नित्यनैमित्तिक परिकर्मापेक्षा भवति विद्या। केवला विद्या मोक्षसाधनभूता न भवति, स्वपरिकरकर्मापेक्षा एव विद्या मोक्षसाधनभूता भवति। स्वपरिकररूपेण का भवति इति चेत् नित्यनैमित्तिकप्रायश्चित्तादि कर्म भवति, तदपि आश्रमोचितं वर्णोचितं च भवति। एतत् कथं ज्ञातव्यम् इति चेत् शास्त्रादवगन्तव्यम्। अतः तत्र सर्वत्रापि अस्मत्कृते शास्त्रमेव प्रमाणं। स्वबुद्ध्या स्वप्रतिभया किमपि विचिन्त्य तदाधारेण एतद् भवितुमर्हति इत्येवं रूपेण भवितुमर्हति वा इत्येवं रूपेण सन्देहादिकं प्रकाशयितुं न शक्यते। सन्देहः एव न शक्यः इति चेत् निर्णयः कथं कर्तुं शक्नोति विरुद्धरूपेण? अतः स्पष्टयति ऊर्ध्वरेतस्सु कथम् इति चेत् तेषां कृते तु कर्मैव परिकर्म भवति। ऊर्ध्वरेतस्तु स्व आश्रमविहितं कर्मैव परिकर्म भवति। ऊर्ध्वरेताः ये वर्तन्ते ते सन्यासिनः, उत्तमाश्रमिणः, चतुर्थाश्रमिणः, तदाश्रमस्य कृते यत् कर्म विहितं तदैव परिकर्म भवति। तदाश्रमस्य कृते तु बहु विहितं वर्तते। मध्यरात्रौ अपि एतेषां कृते एका सन्ध्या विहिता वर्तते, यतोहि सोऽपि सन्ध्याकालः। तद् उक्तं विहितं कर्म, एकभुक्तं विहितं कर्म, तत्सर्वमपि एतेषां कृते दण्डग्रहणं निरन्तरं, दण्डग्रहणपुरस्सरं मन्त्रपुरस्चरणादिकं एतेषां कृते निरन्तरं कर्म। तत् आश्रमोचितमेव कर्म तेषां कृते। त्रिकालस्नानादिकं तेषां कृते विहितं कर्म सर्वेषां कृते एव अस्ति, उत्तमाश्रमिणां कृते तु विशेषतः। काषायग्रहणं दण्डग्रहणं सर्वमपि तेषां कृते तु
विहितमेव कर्म भवति तत्तादृशं विहितं कर्म यद्यद् वर्तते तेषां कृते तदनुतिष्ठन्तः एव ते विद्यायाः अधिकृत अधिकारिणः भवन्ति। नाम स्वाश्रमोचितं कर्म इत्युक्तत्वात् तदाश्रमोचितं कर्मैव तेषां कृते अङ्गरूपेण भवति, अन्याश्रमोचितं कर्म तेषां कृते अङ्गरूपेण भवति इति तु न। तस्मात् आश्रमात् एतस्मिन् आश्रमे एते प्रविष्टाः, अतः तदाश्रमोक्तं निखिलं कर्म यद्वर्तते तत् तैः परित्यक्तव्यमेव, तत् एतेषां कृते अङ्गरूपेण न भवत्येव। यथा गृहस्थाः भवन्ति चेत् तेषां कृते समिधाधानम् अङ्गं भवति वा? न सर्वथा अङ्गं भवति। अतः तत् ते न कुर्वन्ति। तेषां कृते किम् अङ्गं भवति इति चेत् औपासनं सर्वप्रथमम् अङ्गं भवति। अतः तत्तु तैः विधातव्यमेव, अनुसन्धेयमेव। अतः स्पष्टरूपेण वदन्ति ऊर्ध्वरेतसां कृते तु स्व आश्रमविहितं कर्मैव परिकर्म भवति। परितः कर्म परिकर्म नाम विद्यायाः परितः यत् कर्म भवति, पूर्वं विद्यायाः अनन्तरं नाम ब्रह्मविद्यायाः ब्रह्मोपासनात् पूर्वं ब्रह्मोपासनस्य अनन्तरं ब्रह्मोपासनस्य परितः विद्यमानं कर्म तत् परिकर्म इत्यर्थः। यथा अश्वस्य कृते यात्रायां परिकर्मादिकं भवति, तद्वत् अत्रापि विद्यायाः कृते तत्तदाश्रमे तत्तत् परिकर्म भवति, तत् तैः अनुष्ठेयम् इत्यर्थः। तेष्वपि विद्यासम्बन्ध तेषां कृते तर्हि कर्म नास्ति, यतः विद्यासम्बन्धो नास्ति इति वक्तुं न शक्यते। विद्यासम्बन्धः तेषां कृते अस्ति इत्येवं रूपेण शास्त्रं विदधाति। विद्यासम्बन्धः तेषु नाम ऊर्ध्वरेतस्तु उत्तमाश्रमेषु शास्त्रात् अवगम्यते। अतः शास्त्रादेव अवगम्यमाने विषये विप्रतिपत्तिः न कार्या। अतः शास्त्रैकसमधिगम्ये हि यथा शास्त्रम् अभ्युपगमनीयं, नाम शास्त्रम् अनतिक्रम्य अभ्युपगमनीयं, शास्त्रे यथा विहितं तथैव तत्र तु अङ्गीकर्तव्यं। तत्र पुनः अस्माभिः परिचर्चादिकं कर्तुम् अवकाशः नास्ति। तदवकाशः न भवेदिति कृत्वैव शास्त्रं शासनं करोति। अतः शास्त्रमेव अस्मत्कृते परमं प्रमाणम्। बुद्ध्या युक्त्या यत्किमपि अस्माभिः विनिर्णीयते तत् शास्त्र अनुमतं चेदेव तत् प्रमाणम्। शास्त्र अनुमतं नास्ति चेत्, वेदानुमतं नास्ति चेत् तत् अस्मत्कृते प्रमाणं न भवति। युक्त्या यथा कथमपि अस्माभिः चिन्तयितुं शक्यते, तत्कृते नास्ति चेत् एतत्कृते किमर्थम् इत्येवं रूपेण। परन्तु तत् युक्तियुक्तं कदाचित् भवेत्, परन्तु युक्त्या समधिगम्यं निखिलमपि अस्मत्कृते प्रमाणं न। युक्त्या समधिगतं शास्त्रविहितं चेदेव तत् प्रमाणं भवति। एतत् युक्त्या यद्यपि साधितं भवेत्, परन्तु शास्त्रे अविहितत्वात् तत् अस्मत्कृते प्रमाणं नास्ति। यद्यपि युक्त्या न विहितम् एतत्, कुयुक्त्या अस्माभिः साध्यमानं भवति। किमर्थमिति चेत् ज्ञायते युक्त्या एव आश्रमात् आश्रमान्तरं गच्छति इति। आश्रमात् आश्रमान्तरं गच्छति इति चेत् आश्रमान्तरे तत्तदाश्रमस्य कृते विहितं कर्म भवत्येव इति। तदानीं पूर्वाश्रमोक्तं कर्म एतस्य कृते साधनं न भवत्येव। यथा ब्रह्मचर्याश्रमे विहितं निखिलमपि गृहस्थाश्रमे साधनं न भवति, गृहस्थाश्रमे विहितं सर्वमपि ऊर्ध्वरेतसामाश्रमे साधनं न भवति। अतः ऊर्ध्वरेतसाः ये वर्तन्ते तेषां कृते तु विहितं यद्वर्तते तदेव कर्म तेषां कृते परिकर्मरूपेण भवति। अतः तत्परिकर्म आधारेणैव ते विद्यासम्बन्धेन परमपुरुषस्य प्राप्तिं नाम मोक्षाधिकारिणः भवन्ति इत्येवं रूपेण स्पष्टरूपेण अवगम्यते। अतः एतेषां गृहस्थानां कृते तु यज्ञादिश्रुतेः तद्विना विद्यायाम् अधिकारः नास्त्येव। अतः विद्यासम्बन्धार्थं येभिः परिकर्मादिकं यद्वर्तते तत्र अवश्यमेव अनुसन्धानादिकं विधेयम् इत्यर्थः।
सर्वापेक्षा च यज्ञादिश्रुतेरश्ववत् इति एकसूत्रात्मकम् इदं सर्वापेक्षाधिकरणं सम्पूर्णम्। द्वरेतसाङ्कृतेऽपि कर्म वर्तते स्वाश्रमाविहितं कर्म वर्तते कर्म कर्मन् त्यक्त्वा केवलविद्या इति तु न एव नाम पूर्वाश्रमोक्तं कर्म तैः त्यक्तं यज्ञसम्बन्धः नास्ति इत्युक्तम्। अग्निन्दनाध्यधिकरणे केवलं तेषां कृते अग्निसम्बन्धः एव परित्याजितः, अग्निसम्बन्धः एव तत्र न भवेदित्येवं रूपेण सूचितः। तदग्रे शमाद्यधिकरणं तत् अग्रिमे वर्गे आलोकयामः। सपादषड्वादनमुहूर्ते 15 निमेषाभ्यन्तरे एतत् पूर्णं न भवति। एवञ्च अग्रे मत्कृते किञ्चित् अवशिष्टं वर्तते, अतः కొంచెం లేట్ అయింది.